गकारादि श्री गणपति सहस्रनाम स्तोत्रम विनियोगः। ओम अस्य श्री गणपति गकारादि सहस्रनाम माला मंत्रस्य दुर्वासा ऋषिः अनुष्टुप् छन्दः श्री गणपतिर्देवता गं बीजं स्वाहा शक्तिः ग्लौं कीलकं मम सकलभीष्टसिद्ध्यर्थे जपे विनियोगः। करन्यासः ओम अंगुष्ठाभ्यां नमः, श्रीं तर्जनीभ्यां नमः, ह्रीं मध्यमाभ्यां नमः, क्लीं अनामिकाभ्यां नमः, ग्लौं कनिष्ठिकाभ्यां नमः, गं करतलकरपृष्ठाभ्यां नमः। ध्यानम् ओंकारसन्निभमिभाननमिन्दुभालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायेन्महागणपतिम् अतिसिद्धिकान्तं। वन्दे नित्यं गणेशं परगुणयुतं ध्यानसंस्थं त्रिनेत्रम् एकं देवं त्वनेकं परमसुखयुतं देवदेवं प्रसन्नम्। शुण्डादण्डाढ्यगण्डोद्गलितमदजलोल्लोमत्तालिजालं श्रीमन्तं विघ्नराजं सकलसुखकरं श्रीगणेशं नमामि। अथ स्तोत्रम्। ओम गणेश्वरो गणाध्यक्षो गणाराध्यो गणप्रियः गणनाथो गणस्वामी गणेशो गणनायकः गणमूर्तिर्गणपतिर्गणत्राता गणञ्जयः गणपोथ गणक्रीडो गणदेवो गणाधिपः गणज्येष्ठो गणश्रेष्ठो गणप्रेष्ठो गणाधिराट् गणराट् गणगोप्ताथ गणाङ्गो गणदैवतम् गणबन्धुर्गणसुहृद् गणाधीशो गणप्रथः गणप्रियसखा शश्वत् गणप्रियसुहृत् तथा गणप्रियरतो नित्यं गणप्रीतिविवर्धनः गणमण्डलमध्यस्थो गणकेलिपरायणः गणाग्रणीर्गणेशानो गणतीतो गणोच्छ्रयः गण्ड्यो गणहितो गर्जद्गणसेनो गणोद्धतः गणभीतिप्रमथनो गणभीत्यपहारकः गणर्नाहो गणप्रौढो गणभर्ता गणप्रभुः गणसेनो गणचरो गणप्रज्ञो गणैकराट् गणाग्र्यो गणनामा च गणपालनतत्परः गणजिद्गणगर्भस्थो गणप्रवणमानसः गणगर्वपरिहर्ता गणो गणनमस्कृतः गणार्जिताङ्घ्रियुगलो गणरक्षाकृत् सदा गणध्यातो गणगुरुर्गणप्रणयतत्परः गया गणपरित्राता गणाधिहरणोद्धुरः गणसेतुर्गणनुतो गणकेतुर्गणाग्रणः गणहेतुर्गणग्राही गणानुग्रहकारकः गणागणानुग्रहभूर्गणागणवरप्रदः गणस्तुतो गणप्राणो गणसर्वस्वदायकः गणवल्लभमूर्तिश्च गणभूर्तिर्गणेष्टदः गणसौख्यप्रदाता च गणदुःखप्रणाशनः गणप्रथितनामा च गणाभीष्टकरः सदा गणमान्यो गणख्यातो गणवीतो गणोत्कटः गणपालो गणवरो गणगौरवदायकः गणगर्जितसन्तुष्टो गणस्वच्छन्दगः सदा गणराजो गणश्रीदो गणाभयकरः क्षणात् गणमूर्धाभिषिक्तश्च गणसैन्यपुरस्सरः गुणातीतो गुणमयो गुणत्रयविभागकृत् गुणी गुणाकृतिधरो गुणशाली गुणप्रियः गुणपूर्णो गुणाम्भोधिर्गुणभाग्गुणदूरगः गुणागुणवपुर्गौणशरीरो गुणमण्डितः गुणस्रष्टा गुणेशानो गुणेशोऽथ गुणेश्वरः गुणश्रेष्ठजगत्सङ्घो गुणसङ्गो गुणैकराट् गुणप्रविष्टो गुणभूर्गुणीकृतचराचरः गुणप्रवणसन्तुष्टो गुणहीनपराङ्मुखः गुणैकभूर्गुणश्रेष्ठो गुणज्येष्ठो गुणप्रभुः गुणज्ञो गुणसम्पूज्यो गुणैकसदनं सदा गुणप्रणयवान् गौणप्रकृतिर्गुणभाजनं
गुणिप्रणतपादाब्जो गुणिगीतो गुणोज्ज्वलः गुणवान् गुणसम्पन्नो गुणानन्दितमानसः गुणसञ्चारचतुरो गुणसञ्चयसुन्दरः गुणगौरो गुणाधारो गुणसंवृतचेतनः गुणकृद्गुणभिन्नृत्यं गुणाग्र्यो गुणपारदृक् गुणप्रचारी गुणयुग्गुणायुगविवेककृत् गुणाकरो गुणकरो गुणप्रमणवर्धनः गुणगूढचरो गौड सर्वसंसारचेष्टितः गुणदक्षिणसौहार्दो गुणलक्षणतत्त्ववित् गुणहारी गुणकलो गुणसङ्घसखः सदा गुणसंस्कृतसंसारो गुणतत्त्वविवेचकः गुणगर्वधरो गौड सुखदुःखोदयो गुणः गुणाधीशो गुणलयो गुणवीक्षणलालसः गुणगौरवदाता च गुणदाता गुणप्रदः गुणकृतगुणसम्बन्धो गुणभृद्गुणबन्धनः गुणहृदो गुणस्थायी गुणदायी गुणोत्कटः गुणचक्रधरो गौणावतारो गुणबान्धवः गुणबन्धुर्गुणप्रज्ञो गुणप्राज्ञो गुणालयः गुणधाता गुणप्राणो गुणगोपो गुणाश्रयः गुणयायी गुणाधायी गुणपो गुणपालकः गुणाहृततनुर्गौणो गीवार्णो गुणगौरवः गुणवत्पूजितपदो गुणवत्प्रीतिदायकः गुणवद्गीतकीर्तिश्च गुणवद्बद्धसौहृदः गुणवद्वरदो नित्यं गुणवत्प्रतिपालकः गुणवद्गुणसन्तुष्टो गुणवद्रचितस्तवः गुणवद्रक्षणपरो गुणवत्प्रणयप्रियः गुणवच्चक्रसञ्चारो गुणवत्कीर्तिवर्धनः गुणवद्गुणचित्तस्थो गुणवद्गुणरक्षकः गुणवत्पोषणकरो गुणवच्छत्रुसूदनः गुणवत्सिद्धिदाता च गुणवद्गौरवप्रदः गुणवत्प्रवणस्वान्तो गुणवद्गुणभूषणः गुणवत्कुलविद्वेषी विनाशकरणक्षमः गुणीस्तुतगुणो गर्ज प्रलयाम्बुदनिःस्वनः गजो गजपतिर्गर्जद् गजयुद्धविशारदः गजास्यो गजकर्णोऽथ गजराजो गजाननः गजरूपधरो गर्जद् जययूथोद्धुरध्वनिः गजाधीशो गजाधारो गजासुरजयोद्धुरः गजदन्तो गजबरो गजकुम्भो गजध्वनिः गजमायो गजमयो गजश्रीर्गजगर्जितः गजामयहरो नित्यं गजपुष्टिप्रदायकः गजोत्पत्तिर्गजत्राता गजहेतुर्गजाधिपः गजमुख्यो गजकुलप्रवरो गजदैत्यः गजकेतुर्गजाध्यक्षो गजसेतुर्गजाकृतिः गजवन्द्यो गजप्राणो गजसेव्यो गजप्रभुः गजमत्तो गजेशानो गजेशो गजपुङ्गवः गजदन्तधरो गुञ्जन्मधुपो गजवेशभृत् गजच्छन्नो गजाग्रस्थो गजयायी गजाजयः गजराङ्गजयूथस्थो गजगञ्जकभञ्जकः गर्जितोऽज्ञितदैत्यासुरगर्जितत्रातविष्टपः गानज्ञो गानकुशलो गानतत्त्वविवेचकः गानश्लाघी गानरसो गानज्ञानपरायणः गानागमज्ञो गानाङ्गो गानप्रवणचेतनः गानकृद्गानचतुरो गानविद्याविशारदः गानध्येयो गानगम्यो गानध्यानपरायणः गानभूर्गानशीलश्च गानशाली गतश्रमः गानविज्ञानसम्पन्नो गानश्रवणलालसः गानयत्तो गानमयो गानप्रणयवान् सदा गानध्याता गानबुद्धिर्गानोत्सुकमनाः पुनः गानोत्सुको गानभूमिर्गानसीमा गुणोज्ज्वलः गानङ्गज्ञानवान् गानमानवान् गणपेशलः गानवत्प्रणयो गानसमुद्रो गानभूषणः गानसिन्धुर्गानपरो गानप्राणो गणाश्रयः गानैकभूर्गानहृष्टो गानचक्षुर्गणैकदृक् गानमत्तो गानरुचिर्गानविद्वानवित्प्रियः गानान्तरात्मा गानाढ्यो गानाभ्राजत्सभासदा गानमयो गानधरो गानविद्याविशोधकः गानाहितघ्रो गानेन्द्रो गानलीनो गतिप्रियः गानाधीशो गानलयो गानाधारो गतीश्वरः गानवन्मानदो गानभूतिर्गानैकभूतिमान् गानतानततो गानतानदानविमोहितः गुरुर्गुरुधरश्रेणिर्गुरुर्तत्त्वार्थदर्शनः
गुरुस्थितो गुरुगुणो गुरुमायो गुरुप्रियः गुरुकीर्तिर्गुरुभुजो गुरुवक्षा गुरुप्रभः गुरुलक्षणसम्पन्नो गुरुद्रोहपराङ्मुखः गुरुविद्यो गुरुप्राणो गुरुबाहुबलोक्षरयः गुरुदैत्यप्राणहरो गुरुदैत्यापहारकः गुरुगर्वहरो गुह्यप्रवरो गुरुदर्पः गुरुगौरवदायी च गुरुभीत्यपहारकः गुरुसुण्डो गुरुस्कन्धो गुरुजङ्घो गुरुप्रथः गुरुभालो गुरुगलो गुरुश्रीर्गुरुगर्वनुत् गुरुरुगुरुपीनांसो गुरुप्रणयलालसः गुरुमुख्यो गुरुकुलस्थायी गुरुगुणः सदा गुरुसंशयभेत्ता च गुरुमानप्रदायकः गुरुधर्मसदाराध्यो गुरुधर्मनिकेतनः गुरुदैत्यकुलच्छेत्ता गुरुसैन्यो गुरुद्युतिः गुरुधर्माग्रगण्ड्योऽथ गुरुधर्मधुरन्धरः गरिष्ठो गुरुसन्तापशमनो गुरुपूजितः गुरुधर्मधरो गौरधर्माधारो गदापहः गुरुशास्त्रविचारज्ञो गुरुशास्त्रकृतोद्यमः गुरुशास्त्रार्थनिलयो गुरुशास्त्रालयः सदा गुरुमन्तो गुरुश्रेष्ठो गुरुमन्त्रफलप्रदः गुरुस्त्रीगमनोद्दाम प्रायश्चित्तनिवारकः गुरुसंसारसुखदो गुरुसंसारदुःखभीत् गुरुश्लाघापरो गौरभानुखण्डावतंसभृत् गुरुप्रसन्नमूर्तिश्च गुरुशापविमोचकः गुरुकान्तिर्गुरुमयो गुरुशासनपालकः गुरुतन्त्रो गुरुप्रज्ञो गुरुभो गुरुदैवतं गुरुविक्रमसञ्चारो गुरुदृग्गुरुविक्रमः गुरुक्रमो गुरुप्रेष्ठो गुरुपाखण्डखण्डकः गुरुगर्जितसम्पूर्णा ब्रह्मण्डो गुरुगर्जितः गुरुपुत्रप्रियसखो गुरुपुत्रभयापहः गुरुपुत्रपरित्राता गुरुपुत्रवरप्रदः गुरुपुत्रार्तिशमनो गुरुपुत्राधिनाशनः गुरुपुत्रप्राणदाता गुरुभक्तिपरायणः गुरुविज्ञानविभवो गौरभानुवरप्रदः गौरभानुस्तुतो गौरभानुत्रासपहारकः गौरभानुप्रियो गौरभानुर्गौरववर्धनः गौरभानुपरित्राता गौरभानुसखः सदा गौरभानुर्प्रभुर्गौरभानुप्रीतिप्रणशनः गौरीतेजः समुत्पन्नो गौरीहृदयनन्दनः गौरीस्तनन्धयो गौरीमनोवाञ्छितसिद्धिकृत् गौरो गौरगुणो गौरप्रकाशो गौरभैरवः गौरीसनन्दनो गौरीप्रियपुत्रो गदाधरः गौरीवरप्रदो गौरीप्रणयो गौरसच्छविः गौरीगणेश्वरो गौरीप्रमणो गौरभावनः गौरात्मा गौरकीर्तिश्च गौरभावो गरिष्ठदृक् गौतमो गौतमीनाथो गौतमी प्राणवल्लभः गौतमाभीष्टवरदो गौतमाभयदायकः गौतमप्रणयप्रभवो गौतमाश्रमदुःखः गौतमीतीरसञ्चारी गौतमीतीर्थनायकः गौतमापत्परिहारो गौतमाधिविनाशनः गोपतिर्गोधनो गोपो गोपालप्रियदर्शनः गोपालो गोगणाधीशो गोकस्मलनिवर्तकः गोसहस्रो गोपवरो गोपगोपीसुखावहः गोवर्धनो गोपगोपो गोपो गोकुलवर्धनः गोचरो गोचराध्यक्षो गोचरप्रीतिवृद्धिकृत् गोमी गोकष्टसन्त्राता गोसन्तापनिवर्तकः गोष्ठो गोष्ठाश्रयो गोष्ठपतिर्गोधनवर्धनः गोष्ठप्रियो गोष्ठमयो गोष्ठामयनिवर्तकः गोलोको गोलको गोभृत् गोभर्ता गोसुखावहः गोधुग्गोधुगणप्रेष्ठो गोदोग्धा गोमयप्रियः गोत्रं गोत्रपतिर्गोत्रप्रभुर्गोत्रभयापहः गोत्रवृद्धिकरो गोत्रप्रियो गोत्रार्तिनाशनः गोत्रोद्धारपरो गोत्रप्रवरो गोत्रदैवतं गोत्रविख्यातनामा च गोत्री गोत्रप्रपालकः गोत्रसेतुर्गोत्रकेतुर्गोत्रहेतुर्गतक्लमः गोत्रत्राणकरो गोत्रपतिर्गोत्रे सपूजितः गोत्रभिद्गोत्रभित्राता गोत्रभिद्वरदायकः गोत्रभित्पूजितपदो गोत्रभिच्छत्रुसूदनः गोत्रभित्प्रीतितो नित्यं गोत्रभिद्गोत्रपालकः गोत्रभिद्गीतचरितो गोत्रभिद्राज्यरक्षकः गोत्रभिज्जयदायी च गोत्रभित्प्रणयः सदा गोत्रभिद्भयसम्भेता गोत्रभिन्मानदायकः
गोत्रभिद्गोपनपरो गोत्रभित्सैन्यनायकः गोत्राधिपप्रियो गोत्रपुत्रीपुत्रो गिरिप्रियः ग्रन्थज्ञो ग्रन्थकृद्ग्रन्थग्रन्थिभिद्ग्रन्थविघ्नः ग्रन्थादिर्ग्रन्थसञ्चारो ग्रन्थश्रवणलोलुपः ग्रन्थादेनक्रियो ग्रन्थप्रियो ग्रन्थार्थतत्त्ववित् ग्रन्थसंशयसञ्छेदी ग्रन्थवक्ता ग्रहाग्रणीः ग्रन्थगीतगुणो ग्रन्थगीतो ग्रन्थादिपूजितः ग्रन्थारम्भस्तुतो ग्रन्थग्राही ग्रन्थार्थपारदृक् ग्रन्थदृग्ग्रन्थविज्ञानो ग्रन्थसन्दर्भशोधकः ग्रन्थकृत्पूजितो ग्रन्थकरो ग्रन्थपरायणः ग्रन्थपारायणपरो ग्रन्थसन्देहभञ्जकः ग्रन्थकृद्वरदाता च ग्रन्थकृद्वन्दितः सदा ग्रन्थानुरक्तो ग्रन्थज्ञो ग्रन्थानुग्रहदायकः ग्रन्थान्तरात्मा ग्रन्थार्थपण्डितो ग्रन्थसौहृदः ग्रन्थपारङ्गमो ग्रन्थगुणभृद्ग्रन्थिविग्रहः ग्रन्थसेतुर्ग्रन्थहेतुर्ग्रन्थकेतुर्ग्रहाग्रगः ग्रन्थपूज्यो ग्रन्थगेयो ग्रन्थग्रन्थनलालसः ग्रन्थभूमिर्ग्रहश्रेष्ठो ग्रहकेतुर्ग्रहाश्रयः ग्रन्थकारो ग्रन्थकारमान्यो ग्रन्थप्रसारकः ग्रन्थस्रम्मज्ञो ग्रन्थाङ्गो ग्रन्थभ्रमनिवारकः ग्रन्थप्रवणसर्वाङ्गो ग्रन्थप्रणयतत्परः गीतं गीतगुणो गीतकीर्तिर्गीतविशारदः गीतस्फीतयसा गीतप्रणयो गीतचञ्चुरः गीतप्रसन्नो गीतात्मा गीतलोलो गतस्पृहः गीताश्रयो गीतमयो गीततत्त्वार्थकोविदः गीतसंशयच्छेत्ता गीतसङ्गीतशासनः गीतार्थज्ञो गीततत्त्वो गीतातत्त्वं गताश्रयः गीतासारोऽथ गीताकृद्गीताकृद्विघ्ननाशनः गीतासक्तो गीतलीनो गीताविगतसञ्ज्वरः गीतैकदृग्गीतभूतिर्गीतप्रीतो गतालसः गीतवाद्यपटुर्गीतप्रभुर्गीतार्थतत्त्ववित् गीतागीतविवेकज्ञो गीताप्रवणचेतनः गतभिर्गतविद्वेषो गतसंसारबन्धनः गतमायो गतत्रासो गतदुःखो गतज्वरः गतासुहृदगतज्ञानो गतदुष्टाशयो गतः गतार्तिगतसङ्कल्पो गतदुष्टविचेष्टितः गताहङ्कारसञ्चारो गतदर्पो गताहितः गतविघ्नो गतभयो गतागतनिवारकः गतव्यथो गतापायो गतदोषो गतेह परः गतसर्वविकारोऽथ गतगञ्जितकुञ्जरः गतकम्पितभूपृष्ठो गतरुग्गतकल्मषः गतदैन्यो गतस्तैन्यो गतमानो गतश्रमः गतक्रोधो गतग्लानिर्गतम्लानो गतभ्रमः गताभावो गतभवो गततत्त्वार्थसंशयः गयासुरशिरच्छेता गयासुरवरप्रदः गयावासो गयानाथो गयावासी नमस्कृतः गयातीर्थफलाध्यक्षो गयायात्राफलप्रदः गयामयो गयाक्षेत्रं गयाक्षेत्रनिवासकृत् गयावासीस्तुतो गयान्मधुव्रतलसत्कटः गायको गायकवरो गायकेष्टफलप्रदः गायकप्रणयी गाता गायकाभयदायकः गायकप्रमणस्वान्तो गायकः प्रथमः सदा गायकोद्गीतसम्प्रीतो गायकोत्कटविघ्नः गानगेयो गानकेशो गायकान्तरसञ्चरः गायकप्रियदः सस्वद्गायकाधीनविग्रहः गेयो गेयगुणो गेयचरितो गेयतत्त्ववित् गायकत्रासः ग्रन्थो ग्रन्थतत्त्वविवेचकः गाढानुरागो गाढाङ्गो गाढागङ्गाजलोन्वहं गाढावगाढजलधिर्गाढप्रज्ञो गतामयः गणप्रत्यर्थिसैन्योऽथ गाढानुग्रहतत्परः गाढश्लेषरसाभिज्ञो गाढनिवृत्तिसाधकः गङ्गाधरेष्टवरदो गङ्गाधरभयापहः गङ्गाधरगुरुर्गङ्गाधरध्यातपदः सदा गङ्गाधरस्तुतो गङ्गाधराराध्यो गतस्मयः गङ्गाधरप्रियो गङ्गाधरो गङ्गाम्बुसुन्दरः गङ्गाजलरसस्वादचतुरो साङ्गतीरयः गङ्गाजलप्रणयवान् गङ्गातीरविहारकृत् गङ्गाप्रियो गङ्गाजलावगाहनपरः सदा गन्धमादनसंवादो गन्धमादनकेलिकृत्
गन्धानुलिप्तसर्वाङ्गो गन्धलुब्धमधुव्रतः गन्धो गन्धर्वराजोऽथ गन्धर्वप्रियकृत् सदा गन्धर्वविद्यातत्त्वज्ञो गन्धर्वप्रीतिवर्धनः गकारबीजनिलयो गकारो गर्विगर्वनुत् गन्धर्वगणसंसेव्यो गन्धर्ववरदायकः गन्धर्वो गन्धमातङ्गो गन्धर्वकुलदैवतं गन्धर्वगर्वसञ्छेत्ता गन्धर्ववरदर्पः गन्धर्वप्रवणस्वान्तो गन्धर्वगणसंस्तुतः गन्धर्वाचितपादाब्जो गन्धर्वभयहारकः गन्धर्वाभयदः शश्वद्गन्धर्वप्रतिपालकः गन्धर्वगीतचरितो गन्धर्वप्रणयोत्सुकः गन्धर्वगानश्रवणप्रणयी गर्वभञ्जनः गन्धर्वत्राणसन्नद्धो गन्धर्वसमरक्षमः गन्धर्वस्त्रीभिराराध्यो गानं गानपटुः सदा गच्छो गच्छपतिर्गच्छ नायको गच्छ गर्वः गच्छ राजोऽथ गच्छेशो गच्छ राजनमस्कृतः गच्छ प्रियो गच्छ गुरुर्गच्छत्राणकृतोद्यमः गच्छ प्रभुर्गच्छ चरो गच्छ प्रियकृतोद्यमः गच्छ गीतगुणो गच्छ मर्यादाप्रतिपालकः गच्छ धाता गच्छ भर्ता गच्छ वन्द्यो गुरोर्गुरुः गृत्सो गृत्समदो गृत्स समदाभीष्टवरप्रदः गीवार्णगीतचरितो गीवार्णगणसेवितः गीवार्णवरदाता च गीवार्णभयनाशकृत् गीर्वाणगुणसंवितो गीर्वाणारातिसूदनः गीर्वाणधाम गीर्वाणगोप्ता गीर्वाणगर्वहृत् गीर्वाणार्तिहरो नित्यं गीर्वाणवरदायकः गीर्वाणशरणं गीतानाम गीर्वाणसुन्दरः गीर्वाणप्राणदो गन्ता गीर्वाणानीकरक्षकः गुहेहा पूरको गन्धमत्तो गीर्वाणपुष्टितः गीर्वाणप्रयतुत्राता गीतगोत्रो गताहितः गीर्वाणसेवितपदो गीर्वाणप्रथितो गलत् गीर्वाणगोत्रप्रवरो गीर्वाणफलदायकः गीर्वाणप्रियकर्ता च गीर्वाणागमसारवित् गीर्वाणागमसम्पत्तिर्गीर्वाणाभ्यसनापहः गीर्वाणप्रणयो गीतग्रहणोत्सुकमानसः गीर्वाणभ्रमसम्भेता गीर्वाणगुरुपूजितः ग्रहो ग्रहपतिर्ग्राहो ग्रहपीडाप्रणाशनः ग्रहस्तुतो ग्रहाध्यक्षो ग्रहेशो ग्रहदैवतं गृहकृद्ग्रहभर्ता च ग्रहेशानो ग्रहेश्वरः ग्रहाराध्यो ग्रहत्राता ग्रहगोप्ता ग्रहोत्कटः ग्रहगीतगुणो ग्रन्था प्रणेता ग्रहवन्दितः गवी गवीश्वरो गर्वी गर्विष्ठो गर्विगर्वः गवां प्रियो गवान्नाथो गवीशानो गवांपति गव्यप्रियो गवांगोप्ता गविसम्पत्तिसाधकः गविरक्षणसन्नद्धो गवां भयहरः क्षणात् गविगर्वहरो गोदो गोप्रदो गोजयप्रदः गजायुतबलो गण्डगुञ्जनमत्तमधुव्रतः गण्डस्थललसद्दानमिलन्मत्तालिमण्डितः गुडो गुडप्रियो गुण्डगलद्दानो गुडासनः गुडाकेशो गुडाकेशसहायो गुडलड्डुभुग् गुडभुग्गुडभुग्गणयो गुडाकेशवरप्रदः गुडाकेशार्चितपदो गुडाकेशसखा सदा गदाधरार्चितपदो गदाधरवरप्रदः गदायुधो गदापाणिर्गदायुद्धविशारदः गदः गददर्पघ्नो गदगर्वप्रणाशनः गदग्रस्तपरित्राता गदाडम्बरखण्डकः गुहा गुहाग्रजो गुप्तो गुहासायी गुहाशयः गुहप्रीतिकरो गूढो गुढगुल्फो गुणैकदृक् गीर्गीस्पतिर्गिरीशानो गीर्देवी गीतसद्गुणः गीर्देवो गीस्प्रियो गीर्भूर्गीरात्मा गीस्प्रियङ्करः गीर्भूमिगीर्सन्नोऽथ गीः प्रसन्नो गिरीश्वरः गिरिसजो गिरौषायी गिरिराजसुखावः गिरिराजार्चितपदो गिरिराजनमस्कृतः गिरिराजगुहाविष्टो गिरिराजाभयप्रदः गिरिराजेष्टवर्धो गिरिराजप्रपालकः गिरिराजसुतासूनुर्गिरिराजजयप्रदः गिरिव्रजवनस्थायी गिरिव्रजचरः सदा गर्गो गर्गप्रियो गर्गदेहो गर्गनमस्कृतः गर्गभीतिहरो गर्गवरदो गर्गसंस्तुतः गर्गगीतप्रसन्नात्मा गर्गनन्दकरः सदा
गर्गप्रियो गर्गमानप्रदो गर्गारिभञ्जकः गर्गवर्गपरित्राता गर्गसिद्धिप्रदायकः गर्गग्लानिहरो गर्गभ्रमहृद्गर्गसङ्गतः गर्गाचार्यो गर्गमुनिर्गर्गसम्मानभाजनः गम्भीरो गणितप्रज्ञो गणितागमसारवित् गणको गणकश्लाघ्यो गणकप्रणयोत्सुकः गणकप्रवणस्वान्तो गणितो गणितागमः गद्यं गद्यमयो गद्यपद्यविद्याविशारदः गललग्नमहानागो गलदर्चिर्गलसन्मदः गलत्कुष्ठिव्यथाहन्ता गलत्कुष्ठिसुखप्रदः गम्भीरनाभिर्गम्भीरस्वरो गम्भीरलोचनः गम्भीरगुणसम्पन्नो गम्भीरगतिशोभनः गर्भप्रदो गर्भरूपो गर्भापद्विनिवारकः गर्भागमनसन्नासो गर्भदो गर्भशोकनुत् गर्भत्राता गर्भगोप्ता गर्भपुष्टिकरः सदा गर्भाश्रयो गर्भमयो गर्भामयनिवारकः गर्भाधारो गर्भधरो गर्भसन्तोषसाधकः गर्भगौरवसन्धानं गर्भवर्गहृत् गरीयान् गर्वनुद्गर्वमर्दि गर्दमर्दकः गरसन्तापशमनो गुरुराज्यसुखप्रदः गरसन्तापशमनो गुरुराज्यसुखप्रदः फलश्रुतिः नाम्नां सहस्रमुदितं महद्गणपतेरिदं गकारादिजगद्वन्द्यं गोपनीयं प्रयत्नतः यैदं प्रयतः प्रातस्त्रिसन्ध्यं वा पठेन्नरः वाञ्छितं समवाप्नोति नात्र कार्या विचारणा पुत्रार्थी लभते पुत्रान् धनार्थी लभते धनं विद्यार्थी लभते विद्यां सत्यं सत्यं न संशयः भूर्जत्वचि समालिख्य कुङ्कुमेन समाहितः चतुर्थां भौमवारे च चन्द्रसूर्योपरागके पूजयित्वा गणाधीशं यथोक्तविधिना पुरा पूजयेद्यो यथाशक्त्या जुह्याच्च समीदलैः गुरुं सम्पूज्य वस्त्राद्यैः कृत्वा चापि प्रदक्षिणं धारेद्यः प्रयत्नेन स साक्षाद्गणनायकः सुराश्चासुरवर्याश्च पिशाचाः किन्नरोरगः प्रणमन्ति सदा तं वै दुष्ट्वां विस्मितमानसाः राजा सपदि वश्यः स्यात् कामिन्यस्तद्वशो स्थिराः तस्य वंशो स्थिरा लक्ष्मीः कदापि न विमुञ्चति निष्कामो यः पठेदेतद्गणेश्वरपरायणः सप्रतिष्ठां परां प्राप्य निजलोकमवापुनुयात् इदं ते कीर्तितं नाम्नां सहस्रं देवी पावनं न देयं कृपणयाथ सठाय गुरविद्विषे दत्त्वा च भ्रंशमाप्नोति देवतायाः प्रकोपतः इति श्रुत्वा महादेवी तदा विस्मितमानसा पूजयामास विधिवत् गणेश्वरपदद्वयम् श्रीरुद्रयामले महागुप्तसारे शिवपार्वती संवादे गकारादि श्रीगणपतिसहस्रनामस्तोत्रं सम्पूर्णम्।